नमः कल्याणदेवि दे नमोऽस्तु हरिवल्लभे नमो भक्तिप्रिये देवि लक्ष्मीदेवि नमोऽस्तु ते नमो माया मायागृहीताङ्गि नमोऽस्तु हरिवल्लभे सर्वेश्वरि नमस्तुभ्यं लक्ष्मीदेवि नमोऽस्तु ते महामाये विष्णुधर्मपत्नीरूपे हरिप्रिये वाञ्छादात्रिसुरेनि लक्ष्मीदेवी नमोऽस्तु ते सहस्राभे नयनत्रयभूषिते रत्नाधारे सुरेनि लक्ष्मीदेवी नमोऽस्तु ते विचित्रवसने देवि भवदुःखविनाशिनि कुचभारनते देवि लक्ष्मीदेवि नमोस्तु दे। साधका दे देवी, ते साधकाभीष्टदेवि अन्नदानरते नघे विष्वानन्दप्रदे मातल्लक्ष्मीदेवि नमोस्तु ते षट्कोणपद्ममध्यस्थे षडङ्गयुवतीमये ब्रह्माण्यादिस्वरूपे च लक्ष्मीदेवी नमोस्तुते। देवित्वं चन्द्रवदने सर्वसाम्राज्यदायिनि सर्वानन्दकरी देवी लक्ष्मीदेवी नमो पूजाकाले पठेजस्तु स्तोत्रमेतत्समाहितः तस्य गेहे स्थिरा लक्ष्मीर्जायते नात्र संशयः इति त्रैलोक्यमङ्गलं नाम श्रीलक्ष्मीस्तोत्रम्